ओंकारबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्तिः पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराण चतुर्थ स्कंध अथ एकविंशोऽध्यायः। महाराज पृथुंक पक्षरु प्रजामानंकु उपदेश। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयो मुदीरयेत्। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुकाः। मैत्रेय उवाच मौक्तिकैः कुसुमस्रग्भिः दूरकुलैः स्वर्णतोरणैः महासुरभिर्धूर्पैर्मण्डितं तत्र तत्र वै चन्दनो गुरुतोयार्द्र रथाचत्यरमार्गवत् पुष्पाक्षतफलैस्तुक्मैर्लाजैर्र्चिभिर्चितं सवृन्दैः कदलीस्तम्भैः पूगपोतैः परिष्कृतं तरुपल्लवमालाभिः सर्वतः समलङ्कृतं प्रजास्तं दीपवलिभिः संवृता शेषमङ्गलैः अभियोर्मुष्टकन्याश्च मृष्टकुण्डलमण्डिताः शङ्खदुन्दुभिघोषेण ब्रह्मघोषेण तर्त्विजां विवेश भवनं वीर स्तूयमानो गतः मया पूजित पूजयामास तत्र तत्र महाजसा पौराञ्जना पदांस्तास्तान् प्रीतः प्रियवरप्रदः स एवं मदिनन्नव्योध्येचेष्टितः कर्माणि भूयांसि महान् महत्तमः कुर्वन् शशासावनिमण्डलं यशः स्फीतं निधायारुरुहे परं पदम्। सुत उवाच तदाधिराजस्य यशो विजृम्भितं गुणैरशेषैर्गुणवत्सभाजितं क्षत्ता महाभागवतः शतस्पते कौसारविं प्राह गुणन्तमर्चयन्। विदुर उवाच शोभिषिक्तः पृथिवीर्प्रलब्धैशेषसुरारहण बिभ्रत्स वैष्णवं तेजो बाहुर्जाभ्यां दुदोहगाम्। कोन्वस्य कीर्तिं न शृणोत्य विज्ञो
यद्विक्रमोच्छस्तिमशेषभूपा लोकाः सपाला उपजीवन्ति काम मद्यापि तन्मे वदकर्मशुद्धम्। मैत्रेय उवाच गङ्गा यमुनयोर्नद्योरन्तराख्यात्रिमावसन् आरब्धा नैव बुभुजे भोगान् पुण्यजिहासया। सर्वत्र स्खलिता देशः सप्तद्वीपैकदण्डधृक् अन्यत्र ब्राह्मणकुलात् अन्यत्राच्युतगोत्रतः। एकदा सन्माहता तत्र दीक्षा तत्र दिवौकसां समाजो ब्रह्मर्षीणां च राजर्षीणां च सत्तमम्। तस्मिन् अर्हत्सु सर्वेषु स्वर्चितेषु यथार्हतः उत्थितः सदसो मध्ये ताराणामुडुराडिव। प्रांशु पिनयात भुजो गौरः कञ्जारुणेक्षण सुनास सुमुख सौम्य पिनांस सुद्विये स्मितः। व्यूढवक्षा बृहत्श्रोणिर्बलिबल्गुदलोदर आवर्तनाभिराजोऽसि काञ्चनोरुत्वगुरपात्। सूक्ष्मवक्रासितस्निग्धं मूर्धज कम्भुकन्धर महाधने दुकुलाग्रे परिधायोपवीयत। व्यञ्जिता शेषगात्रश्रीर्नियमेनस्तभूषण कृष्णादीनधरः श्रीमान् कुशपाणि कृतोचित। शिशिरस्निग्धताराख्य समैख्यतः समन्ततः कुचिवाणिदमुर्वीश सदः संघर्षयन्निव। चारुचित्रपदं श्लक्ष्मं मृष्टं गुणमविक्रमं सर्वेषामुपकारार्थं तदा अनुवदन्निव। राजोवाच सभ्याः शृणुत भद्रं वः साधवो यागता सत्सु जिज्ञासुभिर्धर्मम् आवेद्यं समनीषितम्। अहं दण्डधरो राजा प्रजानामिह योजितः रक्षिता वृत्तिदः स्वेषु सेतुषु स्थापिता पृथक्। तस्य मे तदनुष्ठानात् जाह्नवुर्ब्रह्मवादिनो लोकास्यु कामसन्दोहा यस्य तुष्यतिष्ठद्रुक्। य उद्धरेत्करं राजा प्रजाधर्मे स्वशिक्षन् प्रजानां समलं भुङ्क्ते भगं च संजायते स। तत्प्रजाभर्तृपिण्डार्थं स्वार्थमेवानसूयवः कुरुताधोक्षदधीय तर्हि मेनुग्रहकृत। जूयं तदनुमोदध्वं पितृदेवर्षयो मळा कर्तृः शास्तु ऋणज्ञातु तुल्यं यत्प्रत्यतत्फलम्। अस्ति यज्ञपतिर्नाम केषाञ्चित् दर्हसत्तमा यः मुत्र च लक्ष्यन्ते ज्योत्स्नावत्यः क्वचिद्भुवः। मनोरुत्थानपादस्य ध्रुवस्यापि महीपते प्रियव्रतस्य राजर्षे रङ्गस्यास्मत्पितुः पितुः। ईदृशा नामथान्योषाम् अजस्य च भवस्य च प्रह्लादस्य बलेश्चापि कृत्यमस्ति गदाभृता। दौहित्रादीनृते मृत्युः श्रुत्यान् धर्मविमोहितान् वर्गस्वर्गापवर्गाणां प्रायेणैकात्महेतुना। यत्पादसेवाभिरुचिस्तपशून्नाम् अशेषजन्मोपचितं मलं धियः सद्यः क्षिणोत्यन्नोऽहमेधति सति यथा पदाङ्गुष्ठविनिःसृता शरीर। विनिर्धूता शेषमनोमलः पुमान् असङ्गविज्ञानविशेषवीर्यवान् जदङ्घ्रिमूले कृतकेतनः पुनर्न संस्कृते क्लेशवहां प्रपद्यते। तमेव जूयं वदतात्मवृत्तिभिः मनोवचः कायगुणैः स्वकर्मभिः अमायिन कामदुघाघ्रिपङ्कजं यथाधिकारावसितार्थसिद्धयः।
असाविहानेकगुणो गुणध्वरः पृथग्विधद्रव्यगुणक्रियोक्तिभिः सम्पद्यतीर्थाशयलिङ्गनामभिर्विशुद्धविज्ञानघनस्वरूपतः प्रधानुकालाशयधर्मसङ्ग्रहे शरीर एष प्रतिपद्यते तनां क्रियाफलत्वेन विभुर्विभाव्यते यथानुलो दारुषु तद्गुणात्मकः अहो ममामि वितरञ्चनुग्रहं हरिं गुरुं यज्ञभुजामुदीश्वरं स्वधर्मयोगेन जयन्ति मामका निरन्तरं क्षोणीतले दृढव्रता मा जातु तेजः प्रभवेन्न हर्दिभिर्स्थितिक्षया तपसया विद्यया च देदीप्यमाने अजितदेवतानां कुले स्वयं राजकुलाद्विजानां ब्रह्मण्यदेवः पुरुषः पुरातनो नित्यं हरेर्यः चरणाभिवन्दनात् अवापलक्ष्मीमनपायिनीं दशो जगत्पवित्रं च महत्त्वमाग्रणीः यत्सेवयाशेष गुहाशयः पुराण विप्रप्रियस्तुष्यति काममीश्वर तदेव तद्धर्मपरैर्विनीतैः सर्वात्मना ब्रह्मकुलं निषेव्यताम् पुमान्लभेतानतिवेलमात्मनः प्रसीदतोऽत्यन्तसमं स्वतः स्वयं जन्नित्यसम्बन्धनिषेवया ततः परं किमत्रास्ति मुखं हविर्भुजाम् अश्नात्यन्तः खलु तत्त्वकोविदैः श्रद्धाहुतं जन्मुख इत्यनामभि न वै तथा चेतनया बहिष्कृते हुतासने यद्ब्रह्म नित्यं विरजं सनातनं श्रद्धा तपो मङ्गलमौनसंयमै समाधिना बिभ्रतिहार्थदृष्टये यत्रेदमादर्शैवावभासते तेषामहं पादसरोजरेणुम् आर्यावहेयाधिकीटमायुः जङ्नित्यदा बिभ्रत आसु पापं नश्यत्यमुं सर्वगुणा भजन्ति गुणायनं शीलधनं कृतज्ञं वृद्धाश्रयं संवृणतेऽनुसम्पदः प्रसीदतां ब्रह्मकुलं गवां च जनार्दनः सानुचरस्य मह्यं मैत्रेयोवाच इति ब्रुवाणं नृपति पितृदेव द्विजातय तुष्टुभुर्हृष्टमनसः साधुवादेन साधवः पुत्रेण जयते लोका नीतिसत्यवती श्रुति ब्रह्मदण्ड हतः पापो जद्वेनोत्तरोत्तमः हिरण्यकशिपुश्चापि भगवन्निन्दया तमः विविख्युरतिगात्सूनो प्रह्लादस्यानुभावत वीरवर्ज्य पितः कृत्या समः सञ्जीव शाश्वती यस्य दृश्यच्युते भक्ति सर्वलोकैकभर्तृः अहो वयं भज्य पवित्रकीर्ते त्वयैव नाथेन मुकुन्दनाथ ज उत्तमश्लोकतमस्य विष्णु ब्रह्मण्यदेवस्य कथां व्यनन्ति नात्यद्भुतमिदं नाथ तवाजिव्यानुशासनं प्रजानुरागमहतां प्रकृतिकरुणात्मनाम् अद्य नस्तमसः पारः स्तयोपासादितः प्रभो भ्राम्यतां नस्तदृष्टीनां कर्मभिर्दैवसङ्गितैः नमो विवृद्धसत्त्वाय पुरुषाय महीयसे जो ब्रह्म क्षत्रमाविश्य बिभर्तीदं स्वतेजसा इति श्रीमद्भागवते महापुराणे आरवंशां संहितायां चतुर्थस्कन्धे एकविंशोऽध्यायः भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोष न विद्यते श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।